Hello, I am Dr. Raghuveer. Om Shri Paramatmane Namaha. Srimad Bhagavad Gita Atha Panchadashodhyayah. Urdhva Moolamadaschakam Ashvaddham Prahuravyayam Chandausi Yasya Parmani Yastau Vedasa Vedavid अधश्चोर्ध्यं प्रस्तुतारस्य तस्य शाखा गुणप्रवृद्ध विषयप्रवालः अधस्य मूल्यानुसन्ततानि कर्मानुबन्धिनि मनुष्यलोके न रूपमस्येह ततोऽफलभ्यते नान्तो न चादिर्न सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्जितव्यै यस्मिन् गतः नानि वर्तन्ति भूयाः तामेव चाड्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रस्तुतपुराणी निर्माणमोहजितसङ्गदोष अध्यात्मनित्य विनिवर्तिकामा द्वन्द्वै विमुखः सुखदुःखसंज्ञैर्गच्छन्तमूढाः पदमव्ययं तत् न तद्भाष्यते सूर्यो न शशाङ्को न पावका यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांसो जीवलोके जीवभूतः सनातना मानसषष्ठीन्द्रियाणि प्रकृतस्थानि कर्षति शरीरौ यदवाप्नोति यच्छप्युत्क्रममतीश्वरा गृहीत्वैतानि सय्याटि वायुर्गन्धनिवेशयात् श्रोतं चक्षुषस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायौ विषयानुपसेवते उत्क्रामन्तं स्थितं वापि पुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति ज्ञानचक्षुषा यतन्तो योगनैश्चैनं पश्यन्त मन्यवस्थितं यतन्तोऽप्यकृतत्मानो नैनं पश्यन्त्य चेतसः यदादित्यगतं तेजो जगद्भास्यते किलं यच्चान्द्रमसि यच्चाग्नौ तत्तेजो विद्धिमामकं गामाविश्य च भूतानि धारयाम्यह मोजसा पुष्णामि चौषधी सर्वसोमभूत्वा रसात्मकः अहं वैष्णो नरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृद्विसन्निविष्टो मत्तः स्मृतिज्ञानमपोहनं च वेदस्य सर्वैरहमेव विद्यो वेदान्तकृद्वेद विदेह चाहम् द्वाविमये पुरुषौ लोके क्षराश्चाक्षर एव च क्षरात् सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्वजहृता यो लोकत्रयमविश्य बिभर्त्यव्यय ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेव मूढो जानाति पुरुषोत्तमं स सर्वविद् भजाति मां सर्वभावेन भारत इति गुह्यतमां शास्त्रम् इदमुक्तं मायानघा एतद्भूत्वा बुद्धिमान् स्यात् कृतस्य भारत ओम तत्सदि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः। ओम श्रीकृष्णार्पणमस्तु। जय श्रीकृष्ण।